कटाक्षैररिकुलभेदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामयी। ॐ ऋषुवाचे ॐ साक्रादया सुरगणा निहते वीरे तस्मिन् दुरात्मनि सुरारिबले च दिव्या तां तुष्टुवो प्रणतिनम्रशिरोधरांसा वाभिप्रशतुलकोद्गं चारुदेया देव्यायया ततमिदं जगदात्मशक्त्या निशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यं भक्त्या नतास्म विदधातु शुभानिशाम्। यस्या प्रभावमतुलं भगवाननन्तो ब्रह्मारस्य नहि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय च अशुभभयस्य मतिं करोतु। या श्री स्वयं सुकृतीनां भवनेश्वरस्मि पापात्मनां प्रगतियां हृदयेषु बुद्धि श्रद्धाशतां कुलजनप्रभवसलजा तां त्वां नतास्म परिपालय देवि विश्वं। किं वर्णयाम तौरूपमचिन्तमेतत् किं चातिविरमसृक्षकारि भूरि किं चाहवे सुचरितानि तवाद्भुतानि सर्वेष्वदेवसुरदेवगणादिकेषु हेतु समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंसभूतो मव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेनो तृप्तिं प्रयाति सकलेषु मखेषु देवी। स्वाहा शिवै पेतृगणस्य च तृप्तिहेतुर् उच्चारसे त्वमत एव जनैः सदा च या मुक्तिहेतुर्व्यचन्ते महाव्रतातो मभ्यस्यसेषु नियतेन्द्रियतत्त्वसारी मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्याशिषा भगवती परमा हि देवी शब्दात्मिका सुरगजुषां निधानम् उद्गीतरम्यपदपाठवतं च साम्नां देवी त्रयी भगवती भवभावनाये वार्ता च सर्वजगतां परमार्थियन्त्री मेधासि देवी विदिताखिलशास्त्रशाला दुर्गासि दुर्गभव सागरनरसिंहा श्रीकैटभारिहृदयकृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईशसहस्रममलं परिपूर्णचन्द्रो बिम्बानुकारिकनकोत्तम कान्तिकान्तम् अद्भुतं बृहत्मातरुषा तथापि वक्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रकुटीकरालो मुद्यक्षशङ्कसदृशाक्षविन्न सद्या प्राणान् मुमोच महिषास्तदतीव चित्रं कर्जीव्यते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन्। नितं बलं सुविपुलं महिषासुरस्य। ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गा। धन्यस्त एव निवृत्तात्मजभृत्यदारा येषां सदभ्युदयदा भवति प्रसन्ना। धर्म्याणि देवि सकलानि सदैव कर्माणि यत्याद्रतः प्रतिदिनं सुकृती करोति। स्वर्गं प्रयाति च ततो भवति प्रसादः लोकत्रयेऽपि फलदाननुदेवि तेन। दुर्गे स्मृता हरसि भीतिमशेषजन्तु स्वस्थै स्मृता मतिमतीव शुभं ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदा रचिता। येभिर्हतैर्जगदुपैति सुखं तथैति कुर्वन्तु नाम नरकाय चिराय पापं। सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तो मत्वेति नूनमहितान् विनिहंसि देवी। द्रष्ट्वैव किं न भवति प्रकरोति भस्म सर्वसुरानर्ष्यद्रहिणोऽसि सहस्रं। लोकन् प्रयान्तु रिपवोऽपि सहस्रपूता इत्थं मतिर्भवति ते स्वपितेति साध्वी। खड्गप्रभानिकर्वे स्फुरणैस्तथोऽग्रे शूलाग्रकान्दिनिन्द्रशोऽसुराणां यन्नागता विलयमंसुमदिन्दुखण्ड योग्याननं तौ विलोकयतं तदेतत् दुर्व्रतव्रतशमनं तव देवि शीलं। रूपं तथैतद्विचिन्त्यं तुल्यमन्ये वीर्यं च हन्तृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेतं केनोपमा भवतु ते स पराक्रमस्य। केनोपमा भवतु ते स पराक्रमस्य। रूपं च शत्रुभयकारतिहारिपुत्रो चित्ते कृपा समरनिष्ठुरता च दृष्टा। त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेनो त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवं रिपुगणा भयमाप्यपास्तु मस्माकमुन्मदसुरारिभवं नमस्ते। ॐ शूलेन पाहि भूदेवी पाहि खड्गेन चाम्बिके घण्टाशूलेन पाहि चापजानि शूलेन च। प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चाद्यर्थघोराणि ते रक्षास्मास्ताभुवम्। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लव सङ्गीनि तैरस्मान् रक्ष सर्वतः। ॐ जया त्वं विजया चैव सङ्ग्रामे च जयप्रदा ममापि विजयं देहि दुर्गा त्वं च साम्प्रतम्।